हरे कृष्णा। स्क्रीन में श्लोका दिख। हरे कृष्णा एवरीवन। Srimad Bhagavatam. We are learning important shlokas. We are in the fourth canto. So today we will learn 31st chapter, 14th shloka from there. Narada insects the Prasitas. Let us start. Repeat after me. 4.31.14. Yatha तरोः मूल निषेचनेन तृप्यन्ति तत् स्कन्द भुज उपशाखाः प्राण उपहारात् च यथा इन्द्रियाणां तथा एव सर्व अर्हणम् अच्युत इज्या लाइन बाय लाइन। यथा तरोर्मूल निषेचनेन तृप्यन्ति तत् स्कन्द भुजोपशाखाः प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वार्हणम् अच्युतेज्या। Two lines. यथा तरोर्मूल निषेचनेन तृप्यन्ति तत् स्कन्द भुजोपशाखाः प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वार्हणम् अच्युतेज्या। पूरा श्लोक। यथा तरोर्मूल निषेचनेन तृप्यन्ति तत् स्कन्द भुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणां तथैव सर्वार्हणम् अच्युतेज्या। Translation. As pouring
water on the root of a tree energizes the trunk, branches, twigs, and everything else, and as supplying food to the stomach enlivens the senses and limbs of the body, simply worshipping the Supreme Personality of Godhead through devotional service automatically satisfies the demigods who are parts of that Supreme Personality. Line by line, सीखेंगे. यथा तरोर्मूलनिषेचनेन यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः तृप्यन्ति तत्स्कन्धभुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणाम् प्राणोपहाराच्च यतेन्द्रियाणाम् तथैव सर्वाहरणम् अच्युतेज्य तथैव सर्वार्हणम् अच्युतेज्य टू लाइन यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणाम् तथैव सर्वार्हणम् अच्युतेज्य प्राणोपहाराच्च यतेन्द्रियाणाम् तथैव सर्वार्हणम् अच्युतेज्य श्लोक यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्धभुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणाम् तथैव सर्वार्हणम् अच्युतेज्य One more time.
यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्दभुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणां तथैव सर्वार्हणम् अच्युतेज्य यथा तरोर्मूलनिषेचनेन तरोर्मूलनिषेचनेन तृप्यन्ति तृप्यन्ति तत्स्कन्दभुजोपशाखाः प्राणोपहाराच्च यथेन्द्रियाणां तथैव सर्वार्हणमच्युतेज्य। This we complete important verses in the fourth canto. तो आज सीखा हुआ एक श्लोक मेरे से पारायण होगा, सिर्फ आपको सुनना। उसके बाद महामंत्र बोलकर इस सत्र को कंक्लूड करके देन वी विल टेक अप द फिफ्थ कैंटो। यथा तरोर्मूलनिषेचनेन तृप्यन्ति तत्स्कन्दभुजोपशाखाः प्राणोपहाराच्च यतेन्द्रियाणां तथैव सर्वार्हणम् अच्युतेज्य। Repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण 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 हरे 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 Hare Rama, Hare Rama, हरे हरे राम हरे राम राम Rama Rama, Hare